अजरामरणम् अनुपमतेजम् अव्ययरूपमखण्डितमचलम्। अजरामरणम् अनुपमतेजम् अव्ययरूपमखण्डितमचलम्। नित्यं शुद्धं बुद्धमनन्तं सत्यज्ञानानन्दस्वरूपम्। नित्यं शुद्धं बुद्धमनन्तं सत्यज्ञानानन्दस्वरूपम्। अत्यन्तामृतकलादित्यं चित्ताह्लादं परमपवित्रम्। अत्यन्तामृतकलादित्यं चित्ताह्लादं परमपवित्रम्। तेजोरूपं गुरुपदतत्त्वं सदसद्रूपं सर्वाधारम्। तेजोरूपं गुरुपदतत्त्वं सदसद्रूपं सर्वाधारम्। लक्षणशुभकर निर्मलयोग्यं साक्षीभूतं निजगुरुतत्त्वम्। लक्षणशुभकर निर्मलयोग्यं साक्षीभूतं निजगुरुतत्त्वम्। हेयं हेयं जननं मरणं ध्येयं ध्येयं निर्गुणतत्त्वं वेदातीतं सद्गुरुरूपं भङ्गं भङ्गं पुनरपि मरणम्। हेयं हेयं जननं मरणं ध्येयं ध्येयं निर्गुणतत्त्वं वेदातीतं सद्गुरुरूपं भङ्गं भङ्गं पुनरपि मरणम्। भङ्गं भङ्गं पुनरपि जननम्। भङ्गं भङ्गं पुनरपि मरणम्। अजरामरणम् अनुपमतेजम् अव्ययरूपमखण्डितमचलम्। नित्यं शुद्धं बुद्धमनन्तं सत्यज्ञानानन्दस्वरूपम्। अत्यन्तामृतकलादित्यं चित्ताह्लादं परमपवित्रम्। तेजोरूपं गुरुपदतत्त्वं सदसद्रूपं सर्वाधारम्। लक्षणशुभकर निर्मलयोग्यं साक्षीभूतं निजगुरुतत्त्वम्। हेयं हेयं जननं मरणं ध्येयं ध्येयं निर्गुणतत्त्वं वेदातीतं सद्गुरुरूपं भङ्गं भङ्गं पुनरपि मरणम्। हेयं हेयं जननं मरणं ध्येयं ध्येयं निर्गुणतत्त्वं वेदातीतं सद्गुरुरूपं भङ्गं भङ्गं पुनरपि मरणम्। भङ्गं भङ्गं पुनरपि जननम्। भङ्गं भङ्गं पुनरपि मरणम्।